काम उवाच धन्यस्तमसि देवेषु परब्रह्मस्वरूपवान् निराकरो अपि साकारो जातो असि भक्तवत्सलः अद्य धन्यं मम जनुस्तपो धन्यतरं च मे यत्तवाङ्घ्रियुगं दृष्टं सर्वदुःखविमोचनम् कारणं सर्वसिद्धीनां धर्मार्थकाममोक्षदम् धन्ये नेत्रयुगे मे अद्य याभ्यां दृष्टपरः पुमान् यं न जानन्ति वेदास्ता साङ्ख्यापादञ्जलादयः नेदि नेत्यभवं तूष्णीं वेदोऽपि यत्र कुण्ठितः अनन्तकोटिब्रह्माण्डरोमकूपाखिलेश्वरः येन मन्त्रेण सोदर्शी मन्त्रो धन्यतरो अपि स श्रीगणेश उवाच सम्यगुक्तं रतिपते न मां ब्रह्मादयो विदुः यदा साकारतां यामि ते अभिजानन्ति मां तदा ममैवानुग्रहाद् कामदृष्टवानसि मां तदा यदो अहं परितुष्टस्ते तपसा मनुना तथा ऋणुमत्तो अखिलान् कामान् कामे कामं ददामि ते ब्रह्मोवाच इति देववचः श्रुत्वा पुनरुजे मनोभवः आनुपूर्व्येण सकलं वृत्तान्तं शिवकारितं तस्मै चागतयदि कामप्रसन्नार्थं प्रदायिने अनङ्गतां स्वस्य रथेराकन्द्रं मनुमेव च अनुष्ठानं चिरकृतं शिवदत्तं वरं तथा वृणोति स्म वरं तस्मात् सुप्रसन्नाद् गजाननात् काम उवाच यदि प्रसन्नो भगवांस्तन्मे देहि सदेहतां मान्यतां सर्वदेवेषु प्राग्वल्लावण्यमेव च भक्तिं दृढां त्वच्चरणे त्रैलोक्यविजयं तथा यदि प्रसन्नो भगवांस्तन्मे देहि सदेहतां मान्यतां सर्वदेवेषु प्राग्वल्लावण्यमेव च भक्तिं दृढां त्वच्चरणे त्रैलोक्यविजयं तथा इति श्रीगणेशपुराण उपासनाखण्डे नासिकापुरविनायकदर्शने अनङ्गवरयाजनं नाम 88तमो अध्यायः।